सर्वगुंसभूतमश्नाति स्वदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तिपदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्य जनेः सुदुःखा हि कृतस्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् येन देवाः पवित्रपदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्य जनेः सुदुःखा हि कृतस्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् येन देवाः पवित्र सर्वगुंसभूतमश्नाति स्वदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तिपदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्य जनेः सुदुःखा हि कृतस्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् येन देवाः पवित्रपदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकम् पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्य जनेः सुदुःखा हि कृतस्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगोहितम् येन देवाः पवित्र